समयः समयः पञ्चवादनं पञ्चवादनं षड्वादनं कः समयः षड्वादनम् उत्तमं कः समयः सप्तवादनम् उत्तमं कः समयः नववादनम् उत्तमं कः समयः अष्टवादनम् उत्तमं कः समयः दशवादनम् उत्तमं कः समयः एकादशवादनम् उत्तमं कः समयः द्वादशवादनम् कः समयः द्वादशवादनम् उत्तमं कः समयः पञ्चवादनम् उत्तमं कः समयः पञ्चवादनम् पञ्चवादनं सपाद पञ्चवादनं सपाद पञ्चवादनं सपाद षड्वादनं कः समयः सपाद षड्वादनम् उत्तमं उत्तमं कः समयः सपाद अष्टवादनम् उत्तमं उत्तमं कः समयः सपाद सप्तवादनम् उत्तमं कः समयः सपाद नववादनम् उत्तमं कः समयः सपाद एकादशवादनम् उत्तमं कः समयः सपाद दशवादनम् उत्तमं कः समयः सपाद द्वादशवादनम् उत्तमं सपाद द्वादशवादनं कः सप समयः पञ्चवादनम् उत्तमं सपाद पञ्चवादनम् उत्तमं कः समयः सार्ध पञ्चवादनं सार्ध पञ्चवादनं कः समयः सार्ध षड्वादनम् उत्तमं सार्ध अष्टवादनम् उत्तमं सार्ध सप्तवादनम् उत्तमं सार्ध नववादनम् उत्तमं सार्ध एकादशवादनम् उत्तमं सार्ध दशवादनम् सम्यक् सार्ध द्वादशवादनम् उत्तमं सार्ध पञ्चवादनम् उत्तमं समीचीनं पञ्चवादनं पञ्चवादनं पादोन पादोन पञ्चवादनं पादोन पाद ऊन पादोन पञ्चवादनं कः समयः पादोन षड्वादनम् उत्तमं पादोन षड्वादनं समीचीनं कः समयः पादोन अष्टवादनम् उत्तमम् उत्तमं कः समयः पादोन सप्तवादनम् उत्तमं पादोन नववादनम् सम्यक् सम्यक् पादोन एकादशवादनम् उत्तमं पादोन दशवादनम् सम्यक् पादोन द्वादशवादनम् पादोन द्वादशवादनम् उत्तमं सपाद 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 सार्ध सार्ध पादोन पादोन वादनम् वादनम् सपाद सार्ध पादोन वादनम् उत्तमम्